पत्रप्रस्तोता भवति श्रीनाथाचार्यः। श्रीवेंकटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। यस्य निश्वसितं वेद यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरं। नमः सभाभ्यः सभापतिभ्यश्च। वर्णोत्पत्तौ मतभेदनिरूपणम् इति विषयम् अधिकृत्य किञ्चित् प्रस्तोष्यामि। वेदाः अनन्ताः नित्याः अपौरुषेयाश्च। ब्रह्मणः निश्वासात् निर्गतानां वेदानां अनन्तरूपेण वर्तमानत्वात् अल्पायुषाम् अल्पमेधोयुक्तानां एकरूपेण वर्तमानस्य कृत्स्नस्य वेदस्य अध्ययनम् अशक्यमिति धिया भगवता बादरायणेन ऋग्यजुस्सामाथर्वणरूपेण चतुर्धा विभागः कृतः। स्मर्यते च भागवते अवतीर्णे महाभागवेदञ्चक्रे चतुर्विधं ऋगथर्व यजुस्साम्नां राशीनुद्धृत्य वर्गशः इति। कृष्णयजुर्वेदभाष्यभूमिकायां सायणाचार्याः वेदस्य निर्वचनम् एवं वदन्ति। इष्टप्राप्त्यरिष्टपरिहारयोः अलौकिकम् उपायं यः ग्रन्थः वेदयति सः वेदः इति। स्मर्यते च प्रत्यक्षेणानुमिथ्या वा यस्तूपायो न बुध्यते एनं विदन्ति वेदेन तस्माद् वेदस्य वेदता इति। वेदः अभीष्टफलदायकान् यागाद्यलौकिकोपायान् बोधयति। वेदोऽखिलो धर्ममूलम् इत्युक्तरीत्या सनातनधर्मस्य मूलाधारभूताः वेदाः। मीमांसादर्शनेपि यागादिरेव धर्मः इत्युच्यते। तादृश वेदोक्तधर्मानुष्ठानेन परमां गतिं प्राप्नुवन्ति सर्वे। स्कान्दे च स्मर्यते वेदोदितं स्वकं कर्म नित्यं कुर्यादतन्द्रितः तद्धि कुर्वन् यथाशक्ति प्राप्नुयात् सद्गतिं पराम् इति। श्रूयते च वेदे यं यं क्रतुमधीते तेन तेनास्येष्टं भवत्यग्नेर्वायोरादित्यस्य सायुज्यं गच्छति इति। अस्य अयमर्थः योऽयमध्येत अग्निष्टोम वाजपेय अश्वमेधादीनां मध्ये यं यं क्रतुसम्बद्धं वेदभागम् अधीते अस्य अध्येतुः पुरुषस्य तेन तेन क्रतुना इष्टं स्वर्गादिरूपं फलं भवति इति। तत्फलं कथं प्राप्नोति इति तत्र स्पष्टीक्रियते। त्रिविधो हि यागः कायिको वाचिको मानसश्चेति। तत्र अध्येतुः वाचिकस्य निष्पत्तौ नास्ति एव, तत्र किमपि विवादः नास्ति। यदि अध्येता अर्थमपि जानाति तदा अध्ययनकाले अर्थानुसन्धानात् मानसोपि निष्पद्यते इति। तस्मात् अयम् अध्येता अज्ञादीनां सायुज्यं गच्छति इति। तादृश क्रतुज्ञानं वेदाध्ययनेनैव सिद्ध्यति। एतदर्थं वेदाध्ययनम् अवश्यं कर्तव्यम् इति निश्चितं। वेदाध्ययनं तु तैत्तिरीय आरण्यके द्वितीयप्रपाठके स्वाध्यायोऽध्येतव्यः इति विहितं। तत्र अध्ययनशब्देन न केवलं पाठमात्रं विहितम्, अर्थसहितं वेदाध्ययनं च विहितं। निरुक्ते च उच्यते स्थाणुरयं भारहारः किलाभूत् अधीत्य वेदं न विजानाति योऽर्थं योऽर्थयित् सकलं भद्रमश्नुते नाकमेति ज्ञानविदूतपाप्मा इति। अपि च वेदविधि ब्राह्मणे सर्वाः देवाः वसन्ति इति तैत्तिरीयारण्यके श्रूयते। यावती इर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणीनाति इति। अस्य सायणभाष्यम् एवं भवति। तैत्तिरीयब्राह्मणे अग्निरवमो देवतानां विष्णुः परमः इति इत्युक्तत्वात् अग्निप्रभृतयः विष्णुपर्यन्ताः यावत्यः देवताः सन्ति ताः सर्वाः अपि देवताः पाठतः अर्थतश्च वेदविधि ब्राह्मणे वसन्ति। एकैकस्मिन् मन्त्रे एकैकः देवः विद्यते प्रतिपाद्यते। ते च मन्त्राः सर्वेपि अध्येतुर्वाचि वेदितुर्मनसि च वर्तते। अतः वेदविदां ब्राह्मणानां सर्वदेवतात्मकं युक्तं। तेभ्यः वेदविद्भ्यः प्रतिदिनं नमस्कुर्यात्। अश्लीलं तदीयम् अशुभं किमपि विद्यमानम् अविद्यमानं वा न कीर्तयेत् इति। एतेन वेदविदः ब्राह्मणस्य सत्कारेण सर्वाः अपि देवताः परितोषयति। एतैः ज्ञायते अवश्यम् अर्थसहितं वेदाध्ययनं कर्तव्यमिति। किन्तु इदानीन्तनकाले विविधैः भाष्यकारैः कृतानि वेदव्याख्यानानि उपलभ्यन्ते। अतः वेदाध्ययनानन्तरं साक्षात् वेदभाष्याध्ययनं कर्तुं शक्यते। किन्तु वेदभाष्यरचनायाः पूर्वं वेदार्थावगमाय सहायभूतानि वेदाङ्गान्येव।
వేదస్య యథార్థజ్ఞానలాభాయ షణ్ణాం వేదాంగానాం అధ్యయనం అవశ్యం కర్తవ్యం ఇది మహాభాష్యే శ్రూయతే. బ్రాహ్మణేన నిష్కారణో ధర్మః షడంగో వేదో ధ్యేయో జ్ఞేయశ్చ ఇది. కాని తాని ఇత్యుక్తే శిక్షా వ్యాకరణం ఛందో నిరుక్తం జ్యోతిషం తథా కల్పశ్చేతి షడంగాని వేదస్యాహుర్మనీషిణః ఇది. తేషు ఆద్యమంగం భవతి శిక్షా ఇది. అస్యాః నిర్వచనం తైత్రీయోపనిషద్భాష్యే సాయణాచార్యైః ఉచ్యతే. శిక్ష్యంతే వేదనీయత్వేన ఉపదిశ్యంతే స్వరవర్ణాద్యుచ్చారణప్రకారः యత్రాసౌ శిక్షా ఇది. స్వరవర్ణాద్యుచ్చారణే దోషः యది ఆయాతి తర్హి మహాన్ హానిः భవతి ఇది పాణినీయశిక్షాయాం నిరూప్యతే. అనక్షరహతాయుష్యం విస్వరం వ్యాధిపీడితం అక్షతా శస్త్రరూపేణ వజ్రం పతతి మస్తకే ఇది. एवं विविधैः ऋषिभिः ग्रथिताः बह्व्यः शिक्षाः विद्यन्ते. तासु कथं वर्णाः उच्चारणीयाः, किं तेषां स्थानं, कथं मारुतः वर्णत्वेन विपरिणमते, कति स्थानानि, कति स्वराः इत्यादयः विषयाः निरूपिताः. ते एव विषयाः वेदे तत्र तत्र आम्नाताः. यथा तैत्रीयोपनिषदि शीक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तशीक्षाध्यायः इत्यादि शिक्षा स्वरूप निरूपणं तत्र कृतम्. एवं तैत्रीय संहितायां द्वितीयकाण्डे विश्वरूपो वै त्वाष्ट्र पुरोहितो देवानामासीत् इत्यस्मिन् अनुवाके इन्द्रशत्रुर्वर्धस्व इत्यत्र शुद्धोच्चारणेन किं फलम् अशुद्धोच्चारणेन का हानिः इत्यादि विषयाः तत्र उपाख्यानरूपेण निरूपितवन्तः. एवं वेदेषु बहुत्र शिक्षाविषयाः दरीदृश्यन्ते. तेषु वर्णोत्पत्तिप्रकारः ऋग्वेदे चत्वारि वाक्परिमिता पदानि इत्यस्मिन् मन्त्रे निरूप्यते. तत्र तदादौ पाणिनीयशिक्षायां किमुक्तम् इति पश्यामः. आत्मा बुद्ध्या समेत्यर्वान् मनोयुङ्क्ते विवक्षया मनः कायाग्निमाहन्ति सप्रेरयति मारुतं मारुतस्तूरसि चरन् मन्द्रञ्जनयति स्वरम् इति तत्र वर्णोत्पत्तिप्रकारः निरूपितः. तत्र किमुक्तवन् तत्र अर्थः एवं वर्तते. आत्मा बुद्ध्या वाच्यार्थान् समेत्य समूहरूपेण ऐक्यं नीत्वा वक्तुमिच्छया बुद्धिस्थान् अर्थान् शब्दवाच्यतां नेतुं कामनया मनोवृत्तिं युङ्क्ते. नियुक्तं सन् मनः कायाग्निं जठरानलमाहन्ति. स कायाग्निः मारुतं प्राणवायुं प्रेरयति. प्रेरितः वायुः पुनः उरसि विचरन् मन्द्रनादोपेतं स्वरं जनयति इति. अयमेव विषयः ऋग्वेदीय शाकलशाखायां द्वितीयाष्टके तृतीयाध्याये चत्वारि वाक्परिमिता पदानि इति मन्त्रे आम्नायते. अस्य मन्त्रस्य दीर्घतमऋषिः त्रिष्टुप्छन्दः वाग्देवता. अस्य मन्त्रस्य वाग्देवताके पशुयागे हविषः पुराणवाक्यात्वेन विनियोगः वर्तते. तत्र मन्त्रपाठः एवं भवति. चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मानीषिणाः गुहात्रीणि निहितानेङ्गायन्ति तुरीयं वाचो मनुष्या वदन्ति इति. अस्य मन्त्रस्य दुर्गाभाष्यम् एवं भवति. दुर्गाचार्याणां भाष्यं. वाक् कृत्स्नायाः वाचः पदानि चत्वारि परिमितानि इति. लोके या वागस्ति सा चतुर्धा विभक्ता इत्यर्थः. तानि पदानि ब्राह्मणाः वेदविदः मनीषिणः मनसः ईशिणः मेधाविनः विदुः विदन्ति जानन्ति इत्यर्थः. तेषां मध्ये त्रीणि पदानि गुहायां निहितानि वर्तन्ते. निहितानि स्थापितानि नेङ्गयन्ति न चेष्टन्ते न प्रकाशन्ते इत्यर्थः. तुरीयं वाचः तुरीयम् इत्युक्ते तुरीयम् इत्युक्ते चतुर्थम् इत्यर्थः. चतुर्थं पदं मनुष्याः वदन्ति व्यक्तमुच्चारयन्ति इति दुर्गाचार्याणां मतम्. अयमे मन्त्रे चत्वारि पदानि इति विद्यते. कानि तानि चत्वारि पदानि इत्यत्र बहवः स्वस्वमतानुरोधेन बहुधा वर्णितवन्तः. तेषु सायणाचार्याः वदन्ति परा पश्यन्ति मध्यमा वैखरीति चत्वारि पदानि भवन्ति इति. तत्र एकैव नादात्मिकया वाक् मूलाधारादुदिता सती परा इत्युच्यते. नादस्य च सूक्ष्मत्वेन दुर्निरूपत्वात् सैव हृदयगामिनी पश्यन्ति इत्युच्यते. सैव बुद्धिङ्गता विवक्षां प्राप्ता मध्यमा इत्युच्यते. एवं अथ यदा सैव वक्त्रे स्थिता ताल्वादिव्यापारेण बहिर्निर्गच्छति तदा वैखरी इत्युच्यते. एवं चत्वारि वाचः पदानि परिमितानि इति. अत्र मनीषिणः इत्युक्ते मनसः स्वामिनः स्वाधीनमनस्काः ब्राह्मणाः वाच्यस्य
शब्दब्रह्मणः अधिगन्तारः योगिनः परादि चत्वारि पदानि विदुः जानन्ति न तु इतरे इति। तत्र पदत्रयाणाम् अन्तर्निहितत्वात् ते न जानन्ति। तत्र तुरीयं पदमेव वैखरी इत्याख्यम् इति संज्ञकं पदमेव सर्वे जानन्ति इति सायणाचार्याः वदन्ति। अपरे तु व्याकरणमतानुसारिणः उच्यन्ते नामाख्यातोपसर्गनिपातभेदेन चत्वारि पदानि भवन्ति इति। तत्र क्रियाप्रधानम् आख्यातं द्रव्यप्रधानं नाम प्राग् उपसृज्यते आख्यातपदस्य इति उपसर्गः प्रादिः उच्चावचेष्वर्थेषु निपतनान् निपाताः अपि तु च इत्यादयः एतेष्वेव सर्वावाक् परिमितानि इति व्याकरणमतानुसारिणः वदन्ति। अत्र मनीषिणः ब्राह्मणाः इत्युक्ते प्रकृतिप्रत्ययादिविभागज्ञाः वाग्योगविदः तानि एतानि पदानि जानन्ति इति। आख्यातोपसर्गनिपातादीनि अप्रसिद्धत्वात् तेषामर्थं ते एव जानन्ति इति। एवं नामानि तु प्रसिद्धार्थत्वात् गवाश्वादीन् अर्थान् सर्वे जानन्ति। अतः तुरीयं चतुर्थं भागं सर्वे व्यवहरन्ति इति अत्र निरूपितवन्तः व्याकरणमतानुसारिणः। एवं वेदवादिनः इति वदन्ति। वेदवादिनः इत्युक्ते ऋषयः। ते वदन्ति सर्ववैदिकवाग्जालस्य सङ्ग्रहरूपाः भूरादयः भूः भुवः स्वः इति। भूरादयः तिस्रः व्याहृतयः। एवं वेदत्रयसारभूतः ओङ्कारः एकः आहत्य चत्वारि पदानि तासां व्याहृतीनामेव सारसङ्ग्रहभूतत्वात् अकाराद्यात्मकस्य प्रणवस्य वेदत्रयसारत्वात् सप्रणवासु व्याहृतिषु सर्वा वाक् परिमिता इति वेदवादिनः वदन्ति। एवं याज्ञिकाः सन्ति। ते वदन्ति मन्त्राः कल्पः ब्राह्मणं लौकिकी वाक् आहत्य चत्वारि पदानि इति। तत्र अनुष्ठेयप्रकाशकः वेदभागः मन्त्रः। एवं अनुष्ठानविधायकः तत्र कल्पोतपूर्ध्वम् इति उच्यते अरुणप्रश्ने। तत्र कल्पशब्देन किम् उच्यते इत्युक्ते अनुष्ठानविधायकब्राह्मणरूपः कल्पः इति। तत्र तादृशः एवं मन्त्रतात्पर्यप्रकाशकः वेदभागः ब्राह्मणं भोगविषयाः गामानया इत्यादिरूपाः व्यावहारिकी वाक् एवमाहत्य चत्वारि पदानि इति याज्ञिकाः वदन्ति। इत्युक्त्वा तत्र वर्णोत्पत्तिविषये एवं मतभेदाः वर्तन्ते। इतोपि सन्ति एवं मतभेदाः विद्यन्ते इत्युक्त्वा अवकाशं दत्तवद्भ्यः सर्वेभ्यः धन्यवादान् समर्प्य विरम्यते।